मृतापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी सुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। रसगंगाधरस्य प्रथमानने अभिनवगुप्त सम्मतं रसस्वरूपम् इदानीं विचार्यते। तत्र समुचित ललित सन्निवेश चारुणा इत्यारभ्य प्राग विनिविष्ट वासना रूपो रत्यादिरेव रसः इति यावत् यह ग्रन्थः वर्तते तस्य प्रतिपदं व्याख्यानं यथा संभवं विहितम्। अस्य वाक्यस्य अभिप्रायः कः इति पूर्वं विचार्यते, तदनन्तरम् अग्रिमः ग्रन्थः प्रारप्स्यते। समुचित ललित सन्निवेश इत्यादि महतः वाक्यस्य अभिप्रायः अयं वर्तते। लोके ये रत्यादेः स्थायी भावस्य उद्बोधस्य कारणानि नायिकादयः पदार्थाः सन्ति ते काव्ये विभाव शब्देन व्यवह्रियन्ते। लोके शकुन्तलादीनां सम्बन्धः दुष्यन्तेनैव भवति। लोकगतायां शकुन्तलायां दुष्यन्तरमणित्वादयः धर्माः भवन्ति, किन्तु कविना काव्येन यदा एते शकुन्तलादयः बोध्यन्ते तदा तेषु शकुन्तलादिषु दुष्यन्तरमणित्वादयः ये विशेषधर्माः सन्ति ते न प्रतीयन्ते। एवं लोके रत्यादेः स्थायी भावस्य यत् कार्यम् अश्रुपातादि भवति स काव्येन समर्पितः यदा भवति, बोधितः यदा भवति तदा अनुभाव शब्देन व्यपदिश्यते। अत्र अपि अश्रुपातादौ दुष्यन्तादेः सम्बन्धः न प्रतीयते। एवं लोके रत्यादेः स्थायी भावस्य ये सहकारिणः भवन्ति चिन्तादयः निर्वेदादयः ते यदि काव्येन समर्प्यन्ते तदा काव्येन बोध्यन्ते तदा ते साधारण्येन प्रतीयन्ते। तत्र दुष्यन्तादीनां व्यक्तिविशेषाणां सम्बन्धः न प्रतीयते। इदमेव साधारण्येन प्रत्यायनं साधारणीकरणम् अपि उच्यते। साधारणीकृताः साधारण्येन प्रतीयमानाः एते कारणकार्यसहकारिणः क्रमेण विभावानुभाव शब्दैः उच्यन्ते। अत्र काव्यसमर्पितेषु शकुन्तलादिषु दुष्यन्तरमणित्वादयः धर्माः विशेषधर्माः न प्रतीयन्ते। तत्र कारणं वर्तते भावना विशेषः। काव्यसमर्पितानां दुष्यन्तादीनां तथा भावना भवति सहृदयैः येन शकुन्तलादयः साधारण्येन प्रतीयन्ते। अयं भावना विशेषः यः वर्तते स सहृदयगत सहृदयतया उल्लासितः भवति। एते विभावादयः काव्येन समर्पिताः भवन्ति। काव्यं चारु भवति, रमणीयं भवति, यतो हि तत्र पदपदार्थानां वाक्यवाक्यार्थानां च सन्निवेशः रसानुकूलत्वेन भवति, रसौचित्येन भवति। अतः काव्यं रमणीयं भवति,
एतेन रमणीयेन काव्येन बोध्यमानाः एते भवन्ति शकुन्तलादयः ये भावना विशेष महिम्ना साधारण्येन प्रतीयन्ते। भावना विशेषस्य कारणं यत्र सहृदयानां सहृदयता भवति एते विभावाः अनुभावाः व्यभिचारिणः पूर्वं पृथक् पृथक् रूपेण प्रतीयन्ते। पुनः एते विभावादयः सम्भूय सम्मिल्य एकं भावना विशेषम् अपरं जनयन्ति। अयं भावना विशेषः काव्य समर्पित विभावादि समुदायेन जन्यते। अतः अयम् एतादृशः भावना विशेषः लोकोत्तरः अलौकिकः उच्यते। विभावादि समुदाय जन्यः भावना विशेषः लोकोत्तरः भवति। अयं भावना विशेषः किं करोति तर्हि उत्तरं वर्तते। अनेन भावना विशेषेण चिद्गतम् आत्मचैतन्यगतम् अंतःकरणस्थितं यत् अज्ञानं वर्तते। तो अज्ञानस्य या शक्तिः आवरण शक्तिः अस्ति, तो अज्ञान कारणात् शुद्धं चैतन्यं यत् वर्तते तत् न प्रकाशते। तो एतादृशेन भावना विशेषेण चिद्गतम् आवरकं यत् वर्तते चित् स्वरूपस्य आच्छादकं यत् वर्तते अज्ञानं तत् अपसार्यते। एवं आवरके अज्ञाने अपसारिते सति यः अंतःकरण प्रभाव प्रभावितः प्रमाता अस्ति तत्र अंतःकरणस्य प्रभावः निरस्यते। स एव अंतःकरण विशिष्टः प्रमाता रूपः जीवः। अंतःकरण प्रभावे निरस्ते सति साक्षिणा एकी भवति, अर्थात साक्षी रूपेण उदितः भवति। आवरके अज्ञाने अपसारिते सति तस्य प्रमातुः जीवस्य परिमित प्रमातृत्वं यत् वर्तते तन्निराक्रियते। ततः यः प्रमाता साक्षी रूपेण यः परिणतः प्रमाता अस्ति स अंतःकरणस्य धर्मान् रत्यादीन् प्रकाशयति। अत्र आनन्दांशे यत् आवरणं वर्तते तद् अपसारितं भवति। तेन भावना विशेषेण आत्मगतः आत्मस्वरूपः आत्मस्वरूपं यत् वर्तते आनन्दः तस्य आवरणं निराकृतं भवति। अतः तेन साक्षी रूपेण आत्मना प्रकाश्यमानः अंतःकरण धर्मः यः रत्यादिः स रसः उच्यते। एवं प्रमात्रा गोचरी क्रियमाणः यः रत्यादिः स पूर्वं वासना रूपेण स्थितः भवति। तो निज स्वरूप भूतः यः आनन्दः तेनैव सह आनन्देनैव सह गोचरी क्रियमाणः विषयी क्रियमाणः यः रत्यादिः स रसः। एवं वक्तुं शक्यते चित् यत् वर्तते चैतन्यम् आत्मा यत् वर्तते यस्य आनन्दांशस्य आवरकं ज्ञानं तादृशेन भावना विशेषेण अपसारितं भवति। तेन आत्मचैतन्येन भगनावरणेन आत्मचैतन्येन प्रकाश्यमानः यः रत्यादिः अंतःकरण धर्मः यः रत्यादिः स रसः उच्यते। तदेव अग्रे प्रतिपादयिष्यते। भग्नावरणया चिता प्रकाश्यमानः अंतःकरण धर्मभूतः यः रत्यादिः स एव रसशब्देन उच्यते। इत्थम् एकः क्रमः भवति। तत्र प्रथमः क्रमः काव्येन शकुन्तलादयः पदार्थाः बोध्यन्ते। तदनन्तरं
सहृदयतावसेन भावनाविशेषः यः सहृदये भवति तेन शकुन्तलादिषु विशेषधर्माणां दुष्यन्तरमणित्वादीनाम् अपसारणं भवति। भावनाविशेषस्य महिम्ना ते शकुन्तलादयः साधारण्येन प्रतीयन्ते। साधारण्येनैव प्रतीयमानत्वात् एते विभावादि शब्देन व्यपदिश्यन्ते। एते विभावादयः काव्यसमर्पितत्वेन सहृदयस्य अन्तःकरणे प्रकाशन्ते। अन्तःकरणं यद्भवति तत्र विभावाद्याकारा साधारणनायिकाद्याकारा चित्तवृत्तिः भवति। पुनः एते विभावादयः विभावाकारा चित्तवृत्तिः विभावाद्याकारा चित्तवृत्तिः सम्मिल्य पुनः अपरं भावना विशेषरूपम् अलौकिकं व्यापारं जनयन्ति एते विभावादयः सम्भूय। अयम् अलौकिकः व्यापारः चैतन्यगतम् आनन्दांशस्य आवरकम् अज्ञानं दूरीकरोति। तदनन्तरम् अन्तःकरणावच्छिन्नं प्रमातृचैतन्यम् अन्तःकरणस्य प्रभावे निरस्ते साक्षी चैतन्य रूपेण परिणमते, अर्थात साक्षी चैतन्येन अभिन्नं भवति। एतत् साक्षी चैतन्यं भग्नावरणा चित् अपि उच्यते। इत्थम् आवरणभङ्गः तदनन्तरं प्रमातृचैतन्यस्य साक्षिरूपेण प्रकाशनं साक्षिरूपतापत्तिः। ततः तेनैव साक्षिणा चैतन्येन अन्तःकरणे स्थितस्य वासनारूपेण विद्यमानस्य रत्यादेः प्रकाशनं भवति। तत्प्रकाशनम् आनन्देन सह भवति। तो आनन्देन सहैव गोचरीक्रियते। अयम् आनन्दः वास्तवः भवति, यतो हि चैतन्यस्य अर्थात् आत्मचैतन्यस्य चितः स्वरूपम् एव वर्तते। आत्मा सच्चित् आनन्दः उच्यते। अतः आनन्देन सहैव प्रकाश्यमानः रत्यादिः रसः उच्यते। एष क्रमः अत्र महता वाक्येन सूच्यते। इत्थं भग्नावरणया चिता निजस्वरूपानन्देन सह प्रकाश्यमानः अन्तःकरणधर्मः रत्यादिः रसः अस्ति इति अभिनवगुप्तादीनां मतं वर्तते। आदिना मम्मटादेः परिग्रहः अस्ति। अग्रे ग्रन्थः वर्तते। ईदृशः एव रसपदार्थः अभिनवगुप्तमते अस्ति। अत्र मम्मटस्य वचनं प्रमाणरूपेण उपन्यस्यते। तथा च आहुः केत मम्मटभट्टाः आहुः व्यक्तः सतैर्विभावाद्यैः स्थायी भावो रसः स्मृतः। विभावादिभिः व्यक्तः व्यक्तिविषयतां प्राप्तः स्थायी भावः रसः उक्तः इति मम्मटेन उक्तम्। अत्र मम्मटीये वाक्ये व्यक्तः शब्दः व्यक्तः इति शब्दः यः प्रयुक्तः तस्य अर्थः क्रियते। व्यक्त शब्दः विहि उपसर्गः अंजुधातुः तप्रत्ययः इत्येषां योगेन निष्पन्नः भवति। अत्र व्युपसर्गस्य अंज धातोः अर्थः अस्ति व्यक्तिः। तप्रत्ययस्य अर्थः विषयः। अतः उच्यते व्यक्तः इति शब्दस्य अर्थः वर्तते व्यक्तो व्यक्तिविषयी कृतः। यः रत्यादि भावः व्यक्तेः विषयः पूर्वं न आसीत्
स एव रत्यादिः व्यक्तेः विषयः क्रियते कैः तद्विभावाद्यैः विभावादयः हि सम्मिल्य लोकोत्तरं व्यापारं जनयन्ति तेन आनन्दांशावरणं यत् वर्तते तस्य विना अपसारणं भवति। ततः निरावरणा भग्नावरणा या वर्तते चित् तयारत्यादि भावः विषयी क्रियते प्रकाश्यते। अत्र विभावादीनां प्रभावः अस्ति। विभावादयः स्वजनित भावना विशेषद्वारा रत्यादि भावस्य व्यक्ति विषयतायाः कारणं भवन्ति। सम्मिलितैः विभावादिभिः भावना विशेषः तेन आवरणभङ्गः पुनश्च व्यक्ति विषयता रत्यादिषु सम्पाद्यते। एवं विभावा सम्मिलिताः विभावादयः भावना विशेष तज्जन्यावरण भंग द्वारा रत्यादिषु व्यक्ति विषयतायाः कारणं भवन्ति। संभूय कारणता वर्तते तेषाम्। अतः इति हेतुस्तदुद्भवे इति वत् एकवचनं देयम्। सम्मिलिताः विभावादयः रत्यादेः व्यक्ति विषयतायाः कारणम्। तो व्यक्तः व्यक्ति विषयीकृतः। तर्हि व्यक्तः इत्यत्र धातुभागेन या व्यक्तिः उच्यते। धातुभागस्य अर्थः धातुरूपस्य भागस्य अस्य पदस्य भागस्य अर्थः व्यक्तिः जा वर्तते सा व्यक्तिः का व्यक्ति पदार्थः कः। तर्हि उच्यते व्यक्तिश्च भग्नावरणाचित्। भग्नं वर्तते आवरणं। कीदृशम् आवरणं किम् आवरणं तो आनन्दांशस्य आवरणम्। तो आनन्दांशस्य आवरणं यस्याः भग्नं सा भग्नावरणा चित् एव व्यक्तिः उच्यते। चित् चैतन्यं यदस्ति तदेव वस्तुतः प्रकाशकं वर्तते। चिदतिरिक्तं सर्वं जडं वर्तते। अंतःकरणादि इंद्रियादि जडः सूर्यप्रकाशादिश्च सर्वः जडः न एतज्जडवर्गः चितं विना प्रकाशितुं शक्नोति। आत्मचैतन्यमेव प्रकाशकम्। चंद्रतारकादिषु यः प्रकाशः यत् तत्प्रकाशानां घटादि प्रकाशकत्वं तत् चित् संबंधादेव वर्तते। तच्चित् भवति प्रकाशिका। अतः सा व्यक्तिः उच्यते। अत्र व्यक्तिः इति शब्दे तिन् प्रत्ययः यः अस्ति स तिन् प्रत्ययः करणे वर्तते। व्यज्यते अनया प्रकाश्यते अनया इति व्यक्तिः। चित् वर्तते। चित् शब्दस्यैव अर्थः आत्मा आत्मचैतन्यम्। अत्र भग्नावरणा चित् यत् वर्तते तेन साक्षी चैतन्यं यदस्ति अपरिमित प्रमातृभावः यस्मिन् भवति। अतः भग्नावरणा चित् व्यक्तिः। यतो हि चिता एव रत्यादयः अत्र किं बहुना अन्यत्र सर्वे प्रकाश्यन्ते आवरणभङ्गे सति। तत्र अग्रिमः ग्रन्थः अस्ति। यथा हि शराबादिना पिहितो दीपः तन्निवृत्तौ सन्निहितान् पदार्थान् प्रकाशयति
स्वयं च प्रकाशते। प्रदीपः यः वर्तते तत्र स्वप्रकाशनस्य परप्रकाशनस्य च शक्तिः अस्ति। किन्तु यदि तत्र प्रदीपः केनचित् पदार्थेन शरावादिना, शरावः नाम मृत्तिका पात्रविशेषः, तेन शरावेन यदि पिहितः भवति, आच्छादितः भवति, यदा प्रदीपः, तदा स स्वयमपि न प्रकाशते एवं स्वसन्निहितं घटादि पदार्थम अपि प्रकाशयितुं न शक्नोति। किन्तु यदा प्रदीपस्य उपरि न्यस्तस्य शरावादेः आवरकस्य पदार्थस्य अपसारणं क्रियते तर्हि स प्रदीपः भग्नावरणः भवति। एवं भग्नावरणः प्रदीपः यथा स्वयं प्रकाशते स्वसन्निहितान् घटपटादीन् पदार्थानपि प्रकाशयति, तथा एव भग्नावरणाचित् आत्मचैतन्यं यद् वर्तते, आवरणरहितम् आत्मचैतन्यं तत् रत्यादीन् प्रकाशयति। आत्मचैतन्यस्य अत्र उपमानं, लोकप्रसिद्धम् उपमानं प्रदीपः दत्तः। यद्यपि प्रदीपोऽपि जडः, तत्र आत्मचैतन्य संबंधादेव प्रकाशकत्वम् अस्ति। किन्तु प्रसिद्धः यः लोकविदितः यः पदार्थः स दृष्टान्तः भवति, आत्मचैतन्यं प्रायेण न जानन्ति। अतः व्यावहारिक दृष्ट्या प्रदीपः अत्र उदाहृतः। यथा प्रदीपः आवरणे अपाकृते सन्निहितान् पदार्थान् प्रकाशयति, एवं आत्मचैतन्यं यदस्ति, या चित् वर्तते, सापि आत्मचैतन्यमपि आवरणे भग्ने सति अंतःकरणे विद्यमानान् रत्यादीन् प्रकाशयति। अंतःकरणे रत्यादयः संस्कार रूपेण सन्ति। आत्मा यह वर्तते, आत्मचैतन्यं यदस्ति तदपि आनन्दस्वरूपम् अस्ति। किन्तु आनन्दरूपेण तस्य अनुभवः सदा न भवति। अतः आनन्दांशस्य आवरकं किमपि अज्ञानं कल्प्यते इति पूर्वं प्रतिपादितम् अस्ति। तर्हि चैतन्यं यदस्ति, अंतःकरणं यदस्ति, तन्मध्ये किंचित् आत्मनः आनन्दस्वरूपस्य आच्छादकम् अज्ञानं कल्प्यते। अज्ञाने अपसारिते सति आत्मचैतन्यम् अंतःकरणधर्मान् रत्यादीन् प्रकाशयति। न केवलान् रत्यादीन् अपितु विभावादि संबलितान्। विभावादयः अपि सहृदयेन भाव्यमानाः तत्रैव अंतःकरणे उत्पद्यन्ते, संस्काररूपेण तत्र भवन्ति। तेपि अंतःकरणधर्मतां प्राप्ताः सन्ति। अंतःकरणे विभावादयः भावनाविशेषवशात् तत्रैव भवन्ति। तैः विभावादिभिः विशिष्टः यः वर्तते रत्यादिरूपः भावः, स भग्नावरणया चिता प्रकाश्यते। एवं भग्नावरणेन आत्मचैतन्येन प्रकाश्यमानः विभावादि संबलितः रत्यादिः रसः उच्यते। अतएव ग्रन्थः अस्ति, यथा हि शरावादिना पिहितः दीपः तन्निवृत्तौ तस्य शरावादेः निवृत्तौ सत्याम् अपसारणे सति सन्निहितान् समीपस्थान् अर्थात् संबद्धान्
पदार्थान् घटपटादीन् प्रकाशयति स्वयं च प्रकाशते। एवं आत्मचैतन्यं विभावादिभिः संबलितान् रत्यादीन् स्वसन्निहितान् रत्यादीन् प्रकाशयति स्वयं च प्रकाशते इति पूर्ववाक्यतः योजनीयं भवति। एवं आत्मचैतन्यं विभावादि संबलितान् रत्यादीन् प्रकाशयति स्वयं प्रकाशते। यथा प्रदीपे स्वप्रकाशकत्वं स्वभिन्नप्रकाशकत्वं च अस्ति तथैव लोके प्रसिद्धं वर्तते। तथैव आत्मचैतन्ये वस्तुतः स्वप्रकाशकत्वं परप्रकाशकत्वं चास्ति। यत् परं प्रकाशयति तस्य स्वप्रकाशने परस्य अपेक्षा वेदांत शास्त्रे न स्वीकृता। आत्मा एव आत्मचैतन्यम् एव परप्रकाशकम्। एतस्मात् परं किमपि तत्त्वं प्रकाशकं नास्ति यत् आत्मचैतन्यं प्रकाशयेत्। अत्र आत्मचैतन्य शब्देन साक्षी चैतन्यं ग्राह्यं। यतोहि आवरणे भग्ने सति अंतःकरण प्रभावस्य निरासे सति अंतःकरणावच्छिन्नं प्रमात्री पदवाच्यं चैतन्यं साक्षी रूपेण प्रकाशते। साक्षिणा एकी भवति। इत्थम् अंतःकरण धर्माः ये सन्ति ते साक्षिणा साक्षी चैतन्येन प्रकाश्याः सन्ति इति वेदांत शास्त्रस्य सिद्धान्तः वर्तते। अतः रत्यादयः अंतःकरणस्य धर्माः सन्ति। अतः साक्षिणा एव साक्षी भाष्यत्वम्। अत्र साक्षी ग्रन्थः अस्ति अंतःकरण धर्माणां साक्षी भाष्यत्वाभ्युपगतेः। साक्षी भाष्यत्वस्य साक्षी प्रकाश्यत्वस्य उपगतेः अभ्युपगतेः स्वीकारात्। अंतःकरणे वर्तमानाः ये सन्ति वासना रूपेण स्थिताः ये सन्ति रत्यादयः भावाः एवं सुख दुःखादयः ये भावाः ते साक्षिणा एव प्रकाश्यन्ते। साक्षी भाष्य इति शब्दे साक्षिणैव भाष्याः साक्षी भाष्याः इति सावधारणं व्याख्यानं कर्तव्यम्। यद्यपि अन्येपि पदार्थाः साक्षिणा एव भाष्यन्ते किन्तु अंतःकरण धर्माणां साक्षिणा एव भाष्यता अस्ति। मध्ये तत्र अंतःकरणस्य प्रमाणवृत्तिः न भवति। साक्षिणा एव भाष्याः साक्षी भाष्याः। एकः न्यायः वर्तते अभक्ष न्यायः। यथा उच्यते अयम् अभक्षः। अस्य अर्थः अस्ति अपः एव भक्षयति जलम् एव भक्षयति। पयो व्रतो ब्राह्मणः तो पय एव व्रतयति अप एव भक्षयति इत्यत्र यथा एवकारं संयोज्य व्याख्यानं तथैव अत्र स्वीकरणीयम्। रत्यादीनां साक्षिणा एव प्रकाशनं भवति। ये बाह्याः विषयाः भवन्ति घटादयः तत्र घटपटादि विषयावच्छिन्नं यत् चैतन्यं वर्तते तत्र चैतन्यस्य आवरकं यत् वर्तते अज्ञानं तस्य विनाशाय अंतःकरणस्य विषयाकार वृत्तिः बहिर्देशे अपेक्षिता भवति। घटादयः हि मलिनसत्त्वाः भवन्ति किन्तु अंतःकरणं विशुद्धसत्त्वं वर्तते। अतः अत्र अंतःकरणे ये रत्यादयः सन्ति तत्र वस्तुतः विशुद्धे अंतःकरणे तथा आवरणं नास्ति। अंतःकरणे ये सन्ति रत्यादयः ते वस्तुतः साक्षिणी एव अध्यस्ताः भवन्ति। अतः ते साक्षी भाष्याः
उच्यन्ते साक्षिणा एव भास्याः तत्र विषयाकार वृत्तिः नोदेति इति मतं वर्तते केषाञ्चन मतं वर्तते। किन्तु बाह्य घटपटादि विषय साक्षात्कारे विषयाकारापि अंतःकरणस्य वृत्तिः अपेक्षिता वर्तते। साक्षिणा एव भास्याः साक्षी भास्याः सन्ति ते अंतःकरण धर्माः साक्षी भास्याः अत्र सन्ति। अंतःकरण धर्माणां साक्षी भास्यत्वस्य अभ्युपगतेः स्वीकृतेः स्वीकारात्। इत्थं पंडितराजेन मम्मटस्य वाक्यम् एतादृशानां रत्यादीनां रसपदार्थतायाः बोधाय मम्मटस्य एतद् वचनम् उद्धृतम्। यत्र व्यक्तशब्दस्य अर्थः वर्तते व्यक्तेः विषयीकृतः। व्यक्तिः अस्ति आवरणरहिता चित्। आवरणरहिता चित् स्वयं प्रकाशते अंतःकरणे विद्यमानान् रत्यादीनपि प्रकाशयति। तर्हि भग्नावरणया चिता प्रकाश्यमानः विभावादि विशिष्टः रत्यादिः रसः इति मम्मटेनापि अभिनवगुप्तस्य रसस्वरूपं प्रतिपादितम्। अत्र उद्धृतं यत् रत्यादयः अंतःकरणस्य धर्माः सन्ति, अतः ते साक्षिणा एव प्रकाश्यन्ते, अतः ते साक्षी भास्याः साक्षिणा एव प्रकाश्याः सन्ति। साक्षिणा अर्थात भग्नावर्णया चिता प्रकाश्यमानत्वात् ते साक्षी भास्याः उच्यन्ते। पुनः प्रश्नः भवति यत् रत्यादयस्तु वासनारूपेण अंतःकरणे तिष्ठन्ति, अतः साक्षात् आत्मना आत्मचैतन्येन साक्षात् ते प्रकाशिताः भवन्ति। किन्तु ये विभावादयः सन्ति, शकुन्तलादयः विभावाः, अश्रुपातादयः अनुभावाः, चिन्तादयश्च, तो एवं विभावादयः जे शकुन्तलादयस्ते तु बहिः सन्ति, बाह्ये जगति भवन्ति। अतः ते तु अंतःकरणस्य धर्माः कथं सन्ति? येन उक्तं कि विभावादि संबलितान् रत्यादीन्। अनेन कथनेन प्रतीयते यत् विभावादयः अपि अंतःकरणस्य धर्माः सन्ति। तर्हि विभावादीनाम् अंतःकरणधर्मत्वं कथं वर्तते? तेषां बहिः सत्वात् इति शङ्कायां सत्याम् अग्रे समाधानं क्रियते। विभावादीनामपि स्वप्नतुर्गादीनामिव रंगरजतादीनामिव साक्षी भास्यत्वम् अविरुद्धम्। स्वप्ने कश्चित् अश्वं पश्यति, तत्र स्वप्ने अश्वस्य प्रतीतिः भवति। तेन अंतःकरणे स्वप्नाश्वस्य स्वप्नतुर्गस्य उत्पत्तिः स्वीक्रियते। स स्वप्नतुर्गः अनिर्वचनीयः स्वीक्रियते। स्व अंतःकरणस्थः एव भवति, अंतःकरणे एव स उत्पद्यते अविद्यावशात् दोषवशात्। अतः अंतःकरण धर्मः यथा स्वप्नतुर्गः अस्ति तथैव अत्र विभावादयोऽपि वस्तुतः तत्रैव उत्पद्यन्ते, काव्येन अंतःकरणे एव बोध्यन्ते। तस्वप्नतुर्गादीनाम् इव अंतःकरणे स्थिताः ये स्वप्नतुर्गादयः अविद्यावशात् स्वप्नकाले जायन्ते, ते वस्तुतः साक्षिणी एव अध्यस्ताः भवन्ति। अंतःकरणधर्माः स्वप्नतुर्गादयः साक्षिणी अध्यस्ताः सन्ति, अतः साक्षिणा एव साक्षात् प्रकाश्यन्ते। स्वप्नतुर्गादीनां स्थितिः स्वप्नात् पूर्वमपि न भवति, पश्चादपि न भवति। अतः स्वप्नतुर्गादयः यथा अंतःकरणस्य धर्माः तथा एतेपि विभावादयः अंतःकरणस्य धर्माः। बाह्य पदार्थस्य दृष्टान्तः अस्ति रंगरजतादीनाम् इव। रंगे रंगधातौ रजतस्य
भ्रमः जायते। तो रंगे अर्थात शुक्तौ रजतस्य भ्रमः, रजतस्य ज्ञानं भवति, रजतस्य प्रत्यक्षं भवति। तत्र शुक्तौ रजतम् अविद्यावशात् उत्पद्यते। शुक्तिस्था अविद्या चाकचिक्यादि दोषेण एवं द्रष्टरि विद्यमानेन रजत संस्कारेण तत्र अविद्या रजत रूपेण उत्पद्यते। तदपि रजतं वस्तुतः साक्षी चैतन्ये एव अध्यस्तम्। सुक्तिकायां तु वर्तमाना या अविद्या सा तु रजत संस्कार साहाय्येन चाकचिक्यादि दोषेण रजतं जनयति, रजिताकारेण प्रतीता भवति। तत्रापि अंतःकरणं चक्षुरिंद्रिय द्वारा सुक्तिकादेशं गच्छति, रंगदेशं गच्छति। यत् इदं रजतं त इदं पदार्थेन अभिलप्यमानं यद् वस्तु वर्तते तदेव सुक्तिः रजतं वास्ति। अतः तत्र अंतःकरणस्य वृत्तिः तत्र भवति। दंडाकारा वृत्तिः बहिः भवति, तद्द्वारा प्रमातृचैतन्यमपि तत्र गच्छति। एवं अंतःकरणस्य प्रमाणवृत्त्या दंडाकारवृत्त्या तत्र सुक्तिदेशे आवरणभंगे सति तत्र वर्तमानेन चैतन्येन एकीभूतम्। एतत् साक्षी चैतन्यम् एव, साक्षी रूपेण प्रमातृचैतन्यमपि भवति। इत्थं साक्षिणी एव चैतन्ये रजतम् अपि यध्यस्तं भवति, यतः तदपि यथा साक्षिणा एव भाष्यते। अत्र वेदान्ते स्वप्न प्रक्रियाया वर्तते एवं भ्रमस्थलीयः यः विचारः वर्तते स सूक्ष्मतया अवगन्तव्यः भवति। एतद् विषये अग्रिम ग्रंथ विषये च विशेष रूपेण अग्रिम सोमवासरतः प्रतिपादयिष्यते। अत्र कार्यान्तरवशात् मध्ये व्यवधानं भविष्यति। अद्य एतावदेव।